ॐ हरीं देवी अस्मानितं पूज्यासनं तत्त्वसफालितं जनार्दनां सस्वदीयकान्तं रूपानुभूतिव्यदेवदत्तं दधिशिरं भक्तभोजन आर्पितं सहस्रं तस्योदयपूर्वेकार्चनं जनं ॐ दक्षिणहस्तकं यासनम् अक्षान्तं फलम् ॐ प्रेषु अन्तं विविध्यं सहस्रकम् ॐ कदलिकपूरम् ॐ प्रयागिक आर्चितं प्रयागतं वरदानां दिव्यमेव खाद्यतं दधिक्षीरं भक्तभोजनं श्यामारत्या ॐ सुखं खाद्यतं दधिक्षीरम् आहार भक्ष्यभोजन नियोगां प्रतिग्रहतमं समर्पयामि। ॐ हरि ओं दीपं सज्जतं वास्तु महानयोगितं मायादीपं गृहतं पूजितुलोकिना श्री आदितं सर्वदेवं ॐ दीपं दीपं ब्रह्म दीपं ज्योतिर्भ्यो नमस्ते नमः। ॐ वरकुंबल महादेव प्रतिकृतं श्री आदितं समर्पयामि। जल से स्नान करो, जल से स्नान करो। जय शिव ओंकारा, प्रभु हरे शिव ओंकारा, ब्रह्मा विष्णु सदा शिव, ब्रह्मा विष्णु सदा शिव, हर भाग्य धारा। ओम जय शिव ओंकारा। एकानन चतुरानन पंचानन राधे स्वामी, पंचानन राधे, हंसासन गरुडासन कृष्ण वाहन साधी। ओम जय शिव ओंकारा। दो भुज चार चतुर्भुज दस भुज अतिशय, तीनों रूप निरतता त्रिभुवन मन मोही। ओम जय शिव ओंकारा। अक्षमाला वनमाला रुंडमाला धारी स्वामी, रुंडमाला धारी, चंदन मृग मद सोहे, चंदन मृग मद सोहे, भोले शिवकारी। ओम जय शिव ओंकारा। श्वेतांबर पीतांबर बाघांबर अंगे स्वामी, बाघांबर अंगे, सनकादिक ब्रह्मादिक, सनकादिक ब्रह्मादिक भूतादिक संगे। ओम जय शिव ओंकारा। करके मथक मंडल चक्र त्रिशूल धरता स्वामी, चक्र त्रिशूल धरता, सुख करता दुख हरता, सुख करता दुख हरता, जग पालन करता। ओम जय शिव ओंकारा। ब्रह्मा विष्णु सदा शिव जानत विवेका स्वामी, जानत विवेका, प्रणवाक्षर में सो तीनों। ओम जय शिव ओंकारा। त्रिगुण सांग की आरत जो कोई नर गावे स्वामी, जो कोई नर गावे, कहत शिवानंद स्वामी, भजत शिवानंद स्वामी, मन वंछित फल पावे। ओम जय शिव ओंकारा, जय शिव ओंकारा, प्रभु हरि शिव ओंकारा, ब्रह्मा विष्णु सदा शिव, ब्रह्मा विष्णु सदा शिव। अर्धांगी धारा ओम जय शिव ओंकारा प्रभु हर शिव ओंकारा। कपूर कर्पूर विद्या द्रविणं तमेव त्वमेव सर्वं मम देव देव त्वमेव सर्वं मम देव देव। ॐ यानि कानि च कानि च प्रार्थितं पदे पदे सर्वतानि आरतिकियमं समर्पयामि। बोलो महादेव की जय, सिद्धेश्वर बाबा की जय, महादेव की जय, सत्यवान सावित्री की जय, गजानन स्वामी की जय, विष्णु भगवान की जय, बोलो पार्वती माता की जय। संस्कृत नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु क्षमारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। ॐ अनुमत्ययममदन्तस्थान धर्मा प्रथम एहनातमः सचित्र पूर्वसद्धसात्व। ॐ राजाधिराज प्रसाहन नमः राजकुमार ॐ काम काम महाकामेश्वर प्रधान कुबेर राज्य महाराज ॐ शास्त्रिक साम्राज्य भुराज्य स्वराज्य भुराज्य धीराज समाहित संत सौभाग्यतं साता प्रति सामर्थ्य कारितं तत्त लोकमारुतिय विशिष्ट मातृवृत्तम् एवं कामादिकं समाहत मन्त्रहीनं चाहीनं भक्तिहीनं जनार्दनम् यदि पूज्यता माया देवी परिपूर्ण तस्मै। जपा छिद्र जपा छिद्र छिद्र शांति कवणी सर्वधर्म छिद्र ब्रह्मण प्रसादनम् अपराधिनं शास्त्रज्ञ माया संकृतं तमे क्षमा देवी प्रसिद्ध परमेश्वरी। प्राप्त पुष्पांजलि आदिकं समर्पयामि। गुरु महादेव की जय, पार्वती माता की जय, गुरु सत्यवान सावित्री की जय, बोलो आदि शक्ति जगत मैया की जय, बजरंगबली महाराज की जय, शनिदेव महाराज की जय, ग्रामपति ठाकुर देवता की जय, मंगला आरती की जय, आज की आनंद की जय, अपने अपने माता पिता की जय, अपने अपने गुरुदेव जी की जय, बोलो आदि शक्ति जगत जननी मैया की जय।